मणिनगर श्री स्वामीनारायण गादी संस्थान, श्री स्वामीनारायण मंदिर, मणिनगर, अहमदाबाद, गुजरात, भारत प्रस्तुत करता है चाणक्य नीति संस्कृत श्लोक। प्रेरक श्री स्वामीनारायण गादी के प्रवर्तमान आचार्य श्री जितेंद्रिय प्रियदास जी स्वामी जी महाराज। अथ सप्तदशः अध्यायः। पुस्तक प्रत्ययाधीतं नाधीतं गुरुसन्निधौ सभामध्ये न शोभन्ते जारगर्भा इव स्त्रियः। कृते प्रतिकृतं कुर्याद् हिंसने प्रतिहिंसनम्। तत्र दोषो न पतति दुष्टे दुष्टं समाचरेत्। यद्दूरं यद्दुराराध्यं यच्च दूरे व्यवस्थितं तत्सर्वं तपसा साध्यं तपो हि दूरतिक्रमम्। लोभश्चेद्गुणेन किं पिशुनता यद्यस्ति किं पातकैः। सत्यं चेत्तपसा च किं शुचिमनो यद्यस्ति तीर्थेन किम्। सौजन्यं यदि किं गुणे सुमहिमा यद्यस्ति किं मण्डनैः। सद्विद्या यदि किं धनैरपयशो यद्यस्ति किं मृत्युना। पिता रत्नाकरो यस्य लक्ष्मीर्यस्य सहोदरा। शङ्खो भिक्षाटनं कुर्यान्नादत्तमुपतिष्ठते। अशक्तस्तु भवेत् साधुर्ब्रह्मचारी च निर्धनः। व्याधिष्ठो देवभक्तश्च वृद्धा नारीपतिव्रता। नान्नोदकसमं दानं न तिथिर्द्वादशी समा। न गायत्र्यः परो मन्त्रो न मातुः परं दैवतम्। तक्षकस्य विषं दन्ते मक्षिकायास्तु मस्तके। वृश्चिकस्य विषं पुच्छे सर्वाङ्गे दुर्जने विषम्। पत्युराज्ञां विना नारी उपोष्य व्रतचारिणी। आयुष्यं हरते भर्तुः सा नारी नरकं व्रजेत्। न दानैः शुध्यते नारी नोपवासशतैरपि। न तीर्थसेवया तद्वद् भर्तुः पादोदकैर्यथा। दानेन पाणिर्न तु कङ्कणेन स्नानेन शुद्धिर्न तु चन्दनेन। मानेन तृप्तिर्न तु भोजनेन। ज्ञानेन मुक्तिर्न तु मण्डनेन। नापि तस्य गृहे क्षौरं पाषाणे गन्धलेपनम्। आत्मरूपं जले पश्यन् शक्रस्यापि श्रियं हरेत्। सद्यः
प्रज्ञहरातुण्डी सद्यः प्रज्ञाकरी वचा सद्यः शक्तिहरा नारी सद्यः शक्तिकरं पयः परोपकरणं येषां जागर्ति हृदये सतां नश्यन्ति विपदस्तेषां सम्पदः स्युः पदे पदे आहारनिद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणां धर्मो हि तेषामधिको विशेषो धर्मेण हीनः पशुभिः समानः दानार्थिनो मधुकरा यदि कर्णतालैर्दूरीकृतः करिवरेण मदान्धबुद्ध्या तस्यैव गण्डयुगमण्डनहानिरेषा भृङ्गः पुनर्विकचपद्मवने वसन्ति राजावेश्ययमो ह्यग्निस्तस्करो बालयाचकौ परदुःखं न जानन्ति अष्टमो ग्रामकण्टकः अधः पश्यसि किं वृद्धे पतितं तव किं भुवि रे रे मूर्ख न जानासि गतं तारुण्यमौक्तिकम् व्यालाश्रयापि विफलापि सकण्टकापि वक्रापि पङ्किलभवापि दुरासदापि गन्धेन बन्धुरसिकेतकि सर्वजन्तोरेको गुणः खलु निहन्ति समस्तदोषान्। इति 17 अध्यायः समाप्तः।